आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। वेदः शिवः शिवो वेदो वेदाध्यायी सदाशिवः। तस्मात् सर्वप्रयत्नेन वेदमेव सदा पठेत्। देवदेवोत्तमदेवते सार्वभौम अखिलाण्डकोटिब्रह्माण्डनायक ऋषिगणवन्द्या सच्चिदानन्दात्मन् ऋग्वेद प्रिया ऋग्वेद सेवाम् अवधारय। श्री गुरुभ्यो नमः। हरि ओम्। आतून इन्द्रक्षुमन्दन् चित्रं ग्रामं संगृहाय महाहस्ते दक्षिणेन विद्माहित्वा तुविमात्रमपोभिः नहित्वा शूरदेवानमट्टासोदित्सन्नम् भीमन्नगां वारयन्ते एतोन्विन्द्रं स्थामेषानं वस्वस्वराजम् नराधसामर्थिषन्नः प्रस्तो अभिराधसालुकुरत् आलो भरदक्षिणेन अभिसव्येन प्रमृषा इन्द्रमालो वसो निर्भाग उपक्रमस्वा भरदृशता दृष्णो जनाम् अदासोष्टरस्य वेदाः इन्द्रय उनुते अस्ति वालो विप्रेभिः सनित्वः अस्माभिः सुतं सर्वे सद्यो युवस्ते वाजा अस्मभ्यं विश्वश्चन्द्राः वसैश्च पक्षो जरन्ते हरिः